हरि ओम आयुभ्यं वर्चस्यगूराय स्पोखमौद्भिदम् इदग्गूहिरण्यं वर्चस्वज्जैत्राय विशतादुमाम् न तद्रक्षाग्नुषि न पिशाचास्तरन्ति देवानामोजाः प्रथमजग्निष्ठेतत जो बिभर्ति दाक्षायणग्गूहिरण्यग्गू सदेवे खुक्रेणुते दीर्घमायुः समनुख्ये खुक्रेणुते दीर्घमायुः जदा बध्नं दाक्षायणा हिरण्यगूंशतानीकाय सुमनस्यमानाः तन्म आबध्नामि शतशारदाय युक्माञ्जरदष्टिर्यथा सम्म मार्कण्डेय महाभाग सप्तकल्पान्त जीवन आयुः आरोग्यम् ऐश्वर्यम् देहि मे मुनिपुङ्गव अश्वत्थामा बलिर्व्यासो हनुमान् च विभीषणः कृपः परशुरामश्च सप्तैते चिरजीविनः क्षित्यब्वायुवियत्तेजो ब्रह्म विष्णुमहेश्वराः मामेव हि सदा पान्तु मार्कण्डेयो भवाम्यहम् आयुष्मान् भव अखंड सौभाग्यवती भव।